वक्तारु प्रेरणा सन्ति अस्माकं परम सम्माननीयाः श्रीमन्तः मनोरञ्जन सेनापति महोदयाः उपस्थिताः सर्वे संस्कृतस्य सेनापतयः अस्माकं संस्कृतशिक्षकाः एवं अस्माकं छात्राः छात्राः मम सौभाग्यं वर्तते अष्टादश अधिक-द्विसहस्रतमे वर्षे अहं मराठीमण्डलं आगतवान्। तदानीं ब्लाक् स्तरे संस्कृतदिवसस्य परिपालनं भवति स्म। इदानीं तु समग्रमण्डलस्तरे इदानीं परिपाल्यते इति बोधस्य विषयः। अहं संस्कृतस्य महत्त्वं वक्तुम् अत्र तदयमानः अस्मि। संस्कृतस्य महत्त्वम् अस्ति भवति अवश्यं भविष्यति तथा मम मुखे वाक् नास्ति संस्कृतस्य महत्त्वं महिमानं वर्णयितुं। परं संस्कृतस्य या स्थितिः अस्ति इदानीं तदुपरि किञ्चित् अहं वदामि। नाम वैश्विकस्तरे संस्कृतस्य स्थानं किमस्ति? अस्माकं जातीय स्तरे संस्कृतस्य स्थानं किमस्ति? अस्माकम् ओडिशा राज्ये इदानीं कथमस्ति संस्कृतस्य स्थितिः? तस्य परिसङ्ख्यानमेव ददामि। एतत् सर्वं यत्किमपि तत्त्वं वर्तते तत्सर्वं वकीलशास्त्रतत्त्वं वर्तते। कुत्र समस्या अस्ति इति तस्य विचारः नैव क्रियते। समस्या यत्र अस्ति तत्रैव यदि अहं विचारं कुर्मः कदाचित् तस्याः समस्यायाः समाधानं नैव भविष्यति। समस्या अस्ति समाधानं किमस्ति इति कृत्वा अग्रे वयं यदि चिन्तनं कुर्मः अवश्यं समाधानं भवति। तदर्थम् अस्माकं शास्त्रे सर्वदा सकारात्मकता एवं तस्य प्रतापचिन्तनं भवेत् इति अस्माकं शास्त्रे निहितं वर्तते। इदं वदामि संस्कृतभाषायां यः विषयः इति द्विधा विषयः। संस्कृतभाषायां ये विषयाः सन्ति यानि तत्त्वानि सन्ति समाजस्य अस्माकं भारते प्रत्येकमपि जनं जानाति। संस्कृतभाषायाम् उपनिबद्धस्य विषयस्य ज्ञानं सर्वत्र विद्यते। कदाचित् संस्कृतभाषां ते न जानन्ति परन्तु संस्कृतभाषायां निबद्धविषयाणां ज्ञानं तेषां सततं वर्तते। छात्राः अपि जानन्ति कथमिति चेत् संस्कृतभाषायां योगः अपि अस्ति। योग विषये कोऽपि न जानाति इति वदति चेत् कथं भवितुमर्हति? संस्कृतभाषायाम् आयुर्वेदशास्त्रम् अस्ति, शिक्षाशास्त्रम् अस्ति, नीतिशास्त्रम् अस्ति। रामायणविषये जनाः जानन्ति, महाभारतविषये जनाः जानन्ति, गीताविषये जनाः जानन्ति। संस्कृतभाषायाः सम्बन्धः समाजे कस्मात् इदानीमपि अस्ति। नास्ति न कदाचित् अभिभाषणसन्दर्भे वयम् एव सामान्यतया वदामः जनाः संस्कृतभाषा न जानन्ति न सूचितानि जनाः संस्कृतभाषां जानन्ति इति कदाचित् तथा विश्वसनीयः वर्तते। संस्कृतभाषायां ये विषयाः सन्ति जनाः जानन्ति तदर्थं समाजे संस्कृतम् अस्ति एव। कदाचित् एवभूतः प्रश्नः अस्माकं समीपे आगच्छति संस्कृतं पठित्वा कथं धनार्जनं? एकं सांख्यिकीयतत्त्वम् अहं प्रस्तावयामि। सांख्यिकीयतत्त्वं संस्कृतभाषायां यत् ज्ञानम् अस्ति यत् तत्त्वम् अस्ति ततः स्वीकृत्य कथम् अर्थः एवम् अस्माकम् आविष्टं तत् पश्यतु। सांख्यिकीयतत्त्वं संस्कृतभाषायां यानि ज्ञानानि सन्ति यत्किमपि तत्त्वमस्ति तम् आधारीकृत्य $489 billion बिजनेस् भवति अस्माकं देशे। $489 billion, $1 billion equal to 100 crores. $489 billion कुतः चेत् संस्कृतभाषायां
उपनिबद्धस्य ज्ञानस्य आधारेण एव एतस्मात् बिजनेस् पैटर्न्स् कथमिति चेत् योगा कुत्रापि वसन्तु विश्वयोगदिवसः इदानीम् अस्माभिः परिपालितः तत्र 115.43 US डॉलर 2025 मध्ये योग स्वीकृत्य तथाविधः किं व्यापारः जातः 115.45 US बिलियन US डॉलर एवं तस्य ग्रोथ रेट कथम् CAGR नाम कंपाउंड एनुअल ग्रोथ रेट कथम् अस्ति चेत् 9 प्रतिवर्षं CAGR कथं वर्तते 9% वर्धनम् एव भवति चेत् इदानीं 150.43 US बिलियन डॉलर्स् अस्ति तर्हि 9% भवति चेत् कथं पश्यामि भवति आयुर्वेदशास्त्रं स्वीकृत्य कथमस्ति इदानीं 2019 मध्ये 4.5 बिलियन US डॉलर बिजनेस् आसीत् इदानीं 2025 14.9 US डॉलर बिलियन डॉलर तस्य ग्रोथ रेट कथमस्ति चेत् CAGR 16.14% तस्य वर्धनम् एव भवति एवं इदानीम् अस्माभिः दृश्यते कुत्रचिदपि वयं गच्छामः मोटिवेशनल् स्पीकर्स् सन्ति अस्माभिः कार्यवशात् जानीमः कदाचित् भवेत् तदानीं मोटिवेशनल् स्पीकर् स्वीकृत्य वयं शृणुमः तत्र कथं बिजनेस् भवति कुत्रचित् भवतु अस्माकं भारते भवतु कुत्रचित् भवतु तत्र संस्कृते ये विषयाः सन्ति यानि नीतिशास्त्राणि सन्ति तानि एव अधिकृत्य वचन्ति महाभारते तथा अस्ति रामायणे तथा अस्ति गीतायां तथा अस्ति कृत्वा यदि मोटिवेशनल स्पीकर बिजनेस करि पश्यामः चेत् 22.43 बिलियन US डॉलर बिजनेस भवति पुनः कथं प्रश्नः संस्कृतं पठिता किं कुर्मः कथं भवति कुत्र केशः कुत्र अस्ति न पश्यामः समाधानं कुत्र अस्ति तत्र गच्छामः छात्राः संस्कृते ये विषयाः अर्थबद्धराः सन्ति कथं ते जानीयुः तथाविध पाठ्यक्रमः निर्मातव्यः तथाविध पाठ्यक्रमः निर्मातव्यः पारम्परिक विद्यालयस्तरे भवतु अथवा महाविद्यालयस्तरे भवतु अथवा विश्वविद्यालयस्तरे भवतु तत्र सर्वं भवति पाठ्यक्रमे उत्कल विश्वविद्यालयस्य प्रोफेसर् सेनापति महोदयाः सन्ति उत्कल विश्वविद्यालयतः एव संस्कृत पाठ्यक्रमस्य विषयाः निर्धारणं भवति कथं विश्वविद्यालयस्य पाठ्यक्रमः भवति कथं महाविद्यालयस्य पाठ्यक्रमः भवति इमे तत्र ब्रह्मसूत्रस्याः सन्ति एतेषां निर्देशेन एतेषां मार्गनिर्देशेन एव पाठ्यक्रमस्य निर्माणं भवति न्यू एजुकेशन पॉलिसी मध्ये कदाचित् भवन्तः कदाचित् श्रुणुयुः इंडिया पॉलिसी भारतीय ज्ञान परंपरा नाम किं चेत् भारतीय ज्ञान परंपरा ज्ञातुं तत्र द्वारा संस्कृतमेव यदि कश्चित् संस्कृतं न जानाति भारतीय ज्ञान परंपरा मध्ये गन्तुम् एव सः नैव शक्नोति न्यू एजुकेशन पॉलिसी मध्ये नूतनशिक्षणेषु इदानीम् अस्ति अनिवार्यरूपेण स्नातकस्तरे स्नातकोत्तरस्तरे यत्र तत्र सामान्य विश्वविद्यालयः भवतु IIT भवतु IIM भवतु यत्र तत्र MBA इंस्टिट्यूशन्स् भवतु तत्र IPS अवश्यं भवति तर्हि यदि भारतीय ज्ञान परम्परायाः स्थापना नूतनशिक्षणेषु अस्ति तर्हि कः पाठयति कः जानाति न संस्कृतं जानाति न संस्कृतं पठति तदनन्तरम् एव सः भारतीय ज्ञान परम्परां पाठयितुं शक्नोति इदानीं प्रतिदिनं कुत्र भवति एकमपि विश्वविद्यालयं तत्रापि विद्यालयं यदि वयं पश्यामः सर्वत्र भारतीय ज्ञानपरम्परायाः तथा न भवति चेत् सा एडिङ्ग् न भवति तत्रापि कश्चित् निर्देशः अस्ति ते अवश्यं तत्र स्थापयन्ति तर्हि संस्कृतं पठित्वा वयं किं कुर्मः समाधानं तत्र समस्या नास्ति
भारतीय ज्ञानपरమైన వేద శాస్త్ర ఆయుర్వేద యోగ కెమిస్ట్రీ तत्र एनालिसिस मैथमेटिक्स केमिस्ट्री बायोलॉजी जूलॉजी फिजिक्स यत्र तत्र अस्माकं विषयक्रमे एकः पाठ्यक्रमः अस्माभिः छात्रेभ्यः संस्कृत वाङ्मये विज्ञानं संस्कृत वाङ्मये प्रथमं विज्ञानम् अस्ति रासायनिकविज्ञानं प्रथममस्ति पदार्थविज्ञानं प्रथममस्ति गणितं प्रथममस्ति सिद्धान्त ज्योतिषं प्रथममस्ति प्राणिविज्ञानं प्रथममस्ति रसायनविज्ञानं प्रथममस्ति तत्सर्वम् अस्माभिः छात्राः पठन्ति न केवलं संस्कृतछात्राणाम् अयं पाठ्यक्रमः इतोपि ये जूलॉजी पठन्ति बॉटनी पठन्ति फिजिक्स पठन्ति साइंस पठन्ति तेऽपि एतत् स्वीकुर्वन्ति तेषां भागः कार्यम् अस्माभिः दलयितः वर्तते तथापि मूलविज्ञानिकम् अस्माभिः स्थापितम् तथैव वैज्ञानिकरीत्या सर्वम् अस्माभिः स्थापितं वर्तते छात्राः तथा अज्ञातः अस्ति यदि पदार्थविज्ञानिनः अत्रापि संस्कृतं पठित्वा आधुनिकपदार्थविज्ञानिनः किमस्ति जानन्ति तत्र समन्वयः भवति कोऽपि घटाः कोऽपि आगमिष्यति इतोपि मुख्यातिथि महोदयाः सन्ति मुख्यवक्तारः सन्ति अन्येपि सन्ति ते अवश्यं भविष्यन्ति हम अधिकं समयं न अस्ति एवं विश्वविद्यालय विश्वे 157 इंस्टीट्यूशन्स संस्कृत विषय स्वीकृत्य तत्र पाठ्यक्रमः प्रचलनं वर्तते विश्वे जर्मनीमध्ये भवतु जापानमध्ये भवतु चीनमध्ये भवतु थाइल्याण्डमध्ये भवतु स्पेन्मध्ये भवतु सर्वत्र विश्वे इतोपि परिवर्तनानि भवन्ति अस्माकं देशे एक परिसंख्यानं चिन्तयन्तु 610 साधारण सर्वकारीय विश्वविद्यालयाः सन्ति 513 प्राइवेट विश्वविद्यालयाः सन्ति तत्र 72 विश्वविद्यालयस्तरे संस्कृत भाषा विभागः वर्तते परन्तु प्राइवेट इंस्टिट्यूशन मध्ये अस्माकं तथा स्थितिः नास्ति तत्रापि अवश्यं भवेत् प्राइवेट यूनिवर्सिटी मध्ये संस्कृतं गमिष्यामि संस्कृते यानि तत्त्वानि सन्ति सर्वं मानवमध्ये अवश्यं तिष्ठति नास्ति चेत् तस्य रिलेशन्शिप् नास्ति वयं वदामः बहु रिलेशन्शिप् समयः अस्ति सर्वं तत्त्वानि ज्ञानं व्यवस्थिते तत्र प्राइवेट यूनिवर्सिटी भवति धनं वर्तते सर्वकारस्य नाम सर्वकारीय विश्वविद्यालयस्य अस्माकं पार्श्वे विद्यालयस्य सः अन्य विषयः प्रकार लैब अस्माकं तथा एव उपलभ्यते इदानीं भविष्यवेदः इति कश्चन पाठः वर्तते तत्र कृषि इति वर्गाणि फार्मिङ्ग् इति भारतसर्वकारस्य एका नीतिः अस्ति आर्गानिक् फार्मिङ्ग् चेत् कृषिः सरलं तत्र सर्वं तत्र प्रोजेक्ट् अपि अस्माकं महाविद्यालये प्रचलति अतः सर्वं नाशयितुं तथा तथा स्टीप् लेखमध्ये टेस्ट् कुर्वन्ति शास्त्रे एवं लिखितं वर्तते तथा वयं पूर्वं चेत् परिणामः आयाति तत्र समन्वयः भवति तत्र परिणामः समीचीनतया आयाति तर्हि छात्रस्य एव दोषः परिणामः न आयाति चेत् पूर्णपरिणामः एवं न दृश्यते तत्र अस्माभिः कार्यं क्रियते पदार्थविज्ञाने कार्यं क्रियते लाइसेन्स् कार्यं क्रियते अस्माकं विचारः अस्माकं महाविद्यालये स्थापितः छात्राः प्रथमः वर्तते तत्र जूलॉजी मध्ये ये छात्राः पठन्ति ते आगत्य उच्चारणं पठन्ति ये बॉटनी छात्राः उच्चारणं पठन्ति वास्तुशास्त्र आर्किटेक्चर मैनेजमेंट स्किल्स तत्सर्वं विदेशात् वैल्यूस् सर्वत्र चिन्ता एव वर्तते एथिक्स् वैल्यूस् समाजज्ञानं नास्ति तथा मूल्यज्ञानं राष्ट्रमानं जायते कथं चेत् राजकीय संस्थापनानि समग्रविश्वं यदा संस्कृतं प्रति पश्यति तर्हि वयं सैनिकाः संस्कृतस्य अग्रिमदशां अवश्यं गच्छामः समस्या कुत्रापि नास्ति समस्या पृष्ठभागे भवेत् समाधानस्य पन्थाः वयम् एवमेव पश्यामः तत्र समाधानस्य द्वारम् अस्ति समाधानस्य द्वारम् अस्ति
समाधानस्य द्वारं उद्घाटयामः तर्हि समस्या नास्ति एव एतावता समस्या उत्तरमस्ति इति मया नैव चिन्त्यते। इदानीं तस्याः अस्माकम् इतोपि रात्रौ आलोचना जाता एड्रेस् समस्या इति अस्ति अनन्तरं वोकेशनल् एजुकेशन् संस्कृतस्य वोकेशनल् एजुकेशन् इति अस्ति सः विषयः केन्द्रीयः अस्ति। इदानीम् अधुनापि अहं केंद्र सर्वकारस्य जातीय शिक्षा नीतौ प्रकाशितानि एव पठनीयानि निश्चितानि सन्ति वंशावसरे तदर्थं संस्कृतस्य स्थाने वोकेशनल् अवश्यं भवति इति तेषां निर्देशः तथापि समाधानम् अवश्यं भवति। केवल यदि समस्या नास्ति आयुष्मसदपि महोदयाः तत्र प्रयत्नशीलाः सन्ति भवतां कुमारचन्द्र मिश्र महाभागाः तथापि प्रयत्नशीलाः सन्ति तत्र अवश्यं तस्याः समस्यायाः समाधानं शीघ्रमेव एव भवति इति मम विचारः विद्यते। अतः कुत्रापि समस्या नास्ति वयमेव अग्रे गच्छामः संस्कृतभाषां स्वीकृत्य संस्कृतविषयं स्वीकृत्य समाजम् इदानीं छात्राः केवलं संस्कृतं स्वीकुर्वन्ति चेत् केवलं इदानीं राष्ट्रसमस्या अहं चिन्तयामि वयं संस्कृतस्य जनाः एवं वदामः संस्कृतं पठति चेत् 100 out of 100 स्वीकरोति कदाचित् उत्तरस्य न चेत् किं सम्भवति तथा नास्ति संस्कृते एवं विषयाः सन्ति तत्र अग्रे तथा टीचर् भवति इति कृत्वा यदि कश्चित् नागरिकः कश्चित् पितावान् इति अवगच्छति तर्हि अवश्यं संस्कृतं पाठयिष्यति। संस्कृतभाषा एकः संस्कृतविषयः अन्यः संस्कृतविषयं स्वीकृत्य संस्कृतभाषां प्रति गच्छामः अवश्यं भवति। तदर्थमेव समाधानं अस्माकं मुखे साधनं भवेत् अस्माकं चिन्तने भवेत् अस्माकं कार्यधारायां भवेत् अस्माकं भवेत् सर्वत्र भवेत्। समाधानम् अस्ति चेत् समस्या नास्ति समस्या जोडामः चेत् क्लेशः। अस्तु धन्यवादः। कृते एवं शिवं वैकल्पिकज्ञः मंडलस्य सर्वेभ्यः शिक्षकेभ्यः अहं धन्यवादाञ्जलिं समर्पयामि। धन्यवादः महोदय। प्रसन्नः मनोहरैः ज्येष्ठाः श्रेष्ठाः यस्मिन् मार्गं प्रदर्शयन्ति तस्मिन् मार्गे गमनेन जीवनम् अवश्यं सफलं भवति इति अस्माभिः जानीमः। अधुना नैके धन्यवादाः। अधुना अहम् अद्यतनकार्यक्रमस्य ये मुख्यवक्ताः सन्ति परमादरणीयः सम्माननीयः व्याकरणादिशास्त्रे ऋतभिपरिश्रमः वेदवेदाङ्गादिशास्त्रे पारङ्गतः सम्माननीयः आदरणीयः मनोरञ्जन सेनापति महोदयः प्रार्थयामि कृपया मञ्चम् आगत्य मुख्यवक्ता अभिभाषणं प्रस्तुतं कुर्वन्तु इति। गुरवः।